एकादश स्कन्धः अथैकादशोऽध्यायः 11th chapter from sloka 26. उद्धव उवाच साधुस्तवोत्तम श्लोकमदः कीदृग्विदः प्रभो भक्तिः त्वय्युपयुज्येत कीदृशी यत् सद्भिरादृता एतन्मे पुरुषाध्यक्ष एतन्मे पुरुषाध्यक्ष लोकाध्यक्ष जगत्प्रभो प्रणतायानुरक्ताय प्रपन्नाय च कथ्यता त्वं ब्रह्म परमं व्योम पुरुषः प्रकृतेः परः अवतीर्णोऽसि भगवन् स्वेच्छोपात पृथक् वपुः श्री भगवानुवाच कृपालुः अकृतद्रोगघातिदिक्षुः सर्वदेहिनाम् सत्यसारो नवध्यात्मा समः सर्वोपकारकः कामेरहत दीर्घान्तो विदुःसुचिर किञ्चनः अनीहो मितभुक्षान्तः स्थिरो मच्छरणो मुनिः अप्रमत्तो गभीरात्मा धृतिर्मांसि शशद्गुणः अमानी मानदः कल्पो मैत्रः कारुणिकः कविः आज्ञायैवं गुणान् दोषान् मया आदिष्टानपि स्वकान् धर्मान् सन्त्यज्य यः सर्वान् मां भजेत न स सत्तमः
ज्ञात्वा ज्ञात्वा त एवैमां यावान्यश्चास्मि यादृशः भजन्ति अनन्यभावेन ते मे भक्ततमामताः मल्लिंगं मद्भक्तजन दर्शन स्पर्शनार्चनम् परिचर्या स्तुतिः प्रह्वगुणकर्मानुकीर्तनम् मत्कथा श्रवणे श्रद्धा मद् अनुध्यानमुद्धव सर्वलाभोपहरणं दास्येन आत्मनिवेदनम् मज्जन्न कर्म कथनं मम पर्वानुमोदनम् गीतताण्डववादित्र गोष्ठीभिः मद्गृहोत्सवः मज्जन्म कर्म कथनं यात्रा बलिविधानं च सर्ववार्षिक पर्वसु वैदिकी तांत्रिकी दीक्षा मदीय व्रतधारणम् मम अर्थास्थापने श्रद्धा स्वतः संहृत्य चोद्यमः उद्यान उपवना क्रीडपुर मंदिर कर्मणि सम्मार्जन उपलेपाभ्यां स एकमण्डलवर्तनैः गृहशुश्रूषणं मह्यं दासवद्यतमायया अमानित्वमदम्बित्वं कृतस्य परिकीर्तनम् अपि दीपावलोकं मेनोपयुञ्ज्यानि वेदितम्
यद्यत् इष्टतमं लोके यच्चाति प्रियमात्मनः तत्तन्निवेदयेन्मह्यं ददानन्त्याय कल्पते सूर्योऽग्निर्ब्राह्मणो गावो वैष्णवखं मरुज्जलम् भूरात्मा सर्वभूतानि भद्रपूजा पदानि मे सूर्ये तु विद्यया त्रय्याय विषाग्नौ यजेतमा आदित्येन तु विभ्राग्रे गोष्पङ्गयवसादिना वैष्णवे बंधु सत्कृत्या हृदिखे ध्यान निष्ठया वायो मुख्य धियातो ये द्रव्ये स्तोय पुरस्कृतैः तण्डिले मन्त्रहृदयैः भोगैरात्मानमात्मनि क्षेत्रज्ञं सर्वभूतेषु समत्वेन यजेतमा दिष्ण्येष्वेष्विति मद्रूपं शङ्खचक्रगदाम्बुजैः युक्तं चतुर्भुजं शान्तं ध्यायन्नर्चेत् समाहितः इष्टापूर्तेन मामेवं यो यजेत समाहितः लभते मयि सद्भक्तिं मत्स्मृति साधु सेवया प्रायेण भक्ति योगेन सत्संगेन विनोद्धव नोपायो विद्यते सन्ध्यं प्रायणं हि सतामहम्
अथैतत्परमं गुह्यं शृण्वतो यदुनन्दन तु गोप्यमपि वक्ष्यामि त्वं मे भृत्यः सुहृत्सखा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 11 अध्यायः।